ஸ்ரீமத் பாகவதம் 4வது ஸ்கந்தம் 30வது அத்தியாயம். அத த்ரிம்ஷோऽध्यायः. விதுர உவாச்ச ये त्वया विहिता ब्रह्मन् सुता प्राचीनबर्हिषः ते रुद्रगीतेन हरिं सिद्धिमापुप्रतोष्यकाम् किं बार्हस्पत्येक परत्रवात कैवल्यनाथ प्रियपार्श्ववर्तिनः आसाद्य देवं गिरिशं यदृच्छया प्रापुः परं नूनमतः प्रचेतसः. मैत्रेय उवाच प्रचेतसो अन्तरुदधौ पितुरादेशकारिणः जपयन्येन तपसा पुरञ्जनमदोषयन्. दशवर्षसहस्रान्ते पुरुषस्तु सनातनः तेषमाविरबुद्कृच्छ्रं शान्तेन शमयन् रुचाः. सुपर्णस्कन्धमारूढो मेरुशृङ्गमिवाम्बुधः पीतवासामणिग्रीव कुर्वन् विधिमिरादिशः. काशिष्णुना कनकवर्णविभूषणेन प्राचद्गपोलवदनो विलसत्किरीटः. अष्टायुधैरनुचरैर्मुनिभिः सुरेन्द्रैः रासेवितो गरुडकिन्नरगीतकीर्तिः. पीनायताष्टभुजमण्डलमध्यलक्ष्म्या स्पर्धश्रिया परिवृतो वनमालयाद्यः. बर्हिष्मतः पुरुष आहसुतान् प्रपन्नान् पर्जन्यनादहृदया सघृणावलोकः. श्रीभगवानुवाच वरं वृणध्वं भद्रं वो यूयं मे नृपनन्दनाः सौहातेनापृथक् धर्मास्तुष्टोऽहं सौहृदेन वः. यो नो स्मरति सन्ध्यायां युष्मान् अनुदिनं नरः तस्य भ्रातृष्वात्मसाम्यं तथा भूतेषु सौहृदम्. ये तु मां रुद्रगीतेन सायं प्रातः समाहिताः स्तुवन्त्यहं कामवरान् दास्ये प्रज्ञां च शोभनाम्. यद्यूयं पितुरादेशम् आग्रहिष्टमुदान्वितः अतो भविष्यति कीर्तिर्लोकाननुभविष्यति. भविता विश्रुतपुत्रो नवमो ब्रह्मणो गुणैः य एतामात्मवीर्येण त्रिलोकीं पूरयिष्यति. कण्ठो प्रम्लोचया लब्धा कन्या कमललोचना तां चापविद्धां जगृहुर्भूरुहा नृपनन्दनाः. क्षुक्षामायामुखे राजा सोमपीयूषवर्षिणीं देशिनीं रोदमानाया निददे सधयान्वितः. प्रजाविसर्ग आदिष्टा पित्रा मामनुवर्तता तत्र कन्यां वरारोहां तामुद्वहतमाचिरम्. अपृथक् धर्मशीलानां सर्वेषां वसुमध्यमा अपृथक् धर्मशीलेयं भूयात् पत्न्यर्पिताशया. दिव्यवर्षसहस्राणां सहस्रमहतौजसः भौमान् भोक्ष्यतः भोगान् वैदिव्यांश्चानुग्रहान् मम. अतमय्यनपायिन्या भक्त्या पक्वगुणाशयाः उपयास्यत मद्धाम निर्विद्य निरयार्धतः. गृहेष्वाविशतां चापि पुंसां कुशलकर्मणां मध्वार्ताय तयामानं
न बन्धाय गृहमताः न व्यभद्रुदये यज्ञो ब्रह्मैतद्ब्रह्मवादिभिः न मोह्यन्ति न शोचन्ति न हृष्यन्ति यतो गताः मैत्रेय उवाच एवं ब्रुवाणं पुरुषार्थभाजनं जनार्दनं प्राञ्जलय प्रचेतसः तद्दर्शनद्वस्ततमरो मला ग्रागृह्णन् कद्गदया सुहृत्तमम् प्रचेतसवूचुः नमो नमः क्लेशविनाशनाय निरूपितोद्धारगुणाह्वयाय मनोवचो वेगपुरोजवाय सर्वाक्षमार्गैर्गदाध्वने नमः शुद्धाय शान्ताय नमश्वनिष्ठाय मनस्य पार्थं विलसत्वयाय नमो जगत्स्थानलयोदयेषु गृहीतमाया गुणविग्रहाय नमो विशुद्धसत्त्वाय हरये हरिमेधसे वासुदेवाय कृष्णाय प्रभवे सर्वसात्वताम् नमः कमलनाभाय नमः कमलमालिने नमः कमलपादाय नमस्ते कमलेक्षण नमः किमलकिञ्चल्कपिशङ्गामलवाससे सर्वभूतनिवासाय नमो युक्ष्महि साक्षिणे रूपं भगवता त्वेतदशेषक्लेशसंक्षयम् आविष्कृतं न क्लिष्टानां किमन्यदनुकम्पितम् एतावत्त्वं हि विभुभिर्भाव्यं दीनेषु वत्सलैः यदनुस्मर्यते काले स्वबुद्ध्या भद्ररन्दन येनोपशान्तिर्भूतानां क्षुल्लकानामपि गताम् अन्तर्हितोऽन्तर्हृदये कस्मान्नो वेदनाशिषः असावेव वरोऽस्माकमेप्सितो जगतपते प्रसन्नो भगवान् येषाम् अपवर्गगुरुर्गतिः वरं वृणीमहोतापि नातत्वत्परतः परात् न ह्यन्तस्वद्विभूतीनां सोऽनन्त इति गीयसे पारिजातेऽञ्जसा लब्धे सारङ्गोऽन्यन्न सेवते त्वदङ्घ्रिमूलमासाद्य साक्षात् किं वृणीमहि यावत्ते मायया स्पृष्टा भ्रममाम इह कर्मभिः तावद्भवत्प्रसङ्गानां सङ्गस्यान्नो भवे तुलयामलवेनापि न स्वर्गं न अपुनर्भवम् भगवत्सङ्गिसङ्गस्य मर्त्यानां किमुताशिषः यत्रेद्यन्ते कथामृष्टास्तृष्णाया प्रशमो यतः निर्वैरं यत्र भूतेषु नोद्वेगो यत्र कश्चन यत्र नारायण साक्षात् भगवान् यासिनां गतिः संस्तूयते सत्कथासु मुक्तसङ्घैः पुनः पुनः तेषां विचरतां पद्भ्यां तीर्थानां पावनेच्छयां भीतस्य किं न रोचेत तावकानां समागमः वयं तु साक्षात् भगवन् भवस्य प्रियस्य साक्षुक्षणसङ्गमेन स तु चिकित्सयस्य भवस्य मृत्योर्विषक्तमं त्वाद्य गतिं गता स्मः यन्न स्वदीतं गुरवः प्रसादिता विप्राश वृद्धाश सदानुवृत्त्या आर्यानता सुहृदो भ्रातरश्च सर्वाणि भूतान् अनुसूययैव
यन्न सुतप्तं तपयेतदीश निरन्दसां कालमदभ्रमप्सु सर्वं तदेतत्पुरुषस्य भूम्नो वृणीमहेते परितोषणाय मनुस्वयंभूर्भगवान् भवश्येन्ये तपोज्ञानविशुद्धसत्त्वाः अदृष्टपारा अपि यन्महिम्नः स्तुवन्त्यतो त्वात्मसमं गृणीमः नमः समया शुद्धाय पुरुषाय पराय च वासुदेवाय सत्त्वाय तुभ्यं भगवते नमः। मैत्रेय उवाच इति प्रचेतोभिरभिष्टुतो हरिः प्रीतस्ततेत्याह शरण्यवत्सलः अनिच्छतां यानमतृप्तचक्षुषां ययो स्वधामान् अपवर्गवीर्यः अथ निर्याय सलिलात् प्रचेतस उदन्वतः वीक्ष्याकुप्यन्द्रुमैः षण्णां गां गां रोद्धुमिवोश्रितैः ततोऽग्निमारुतो राजन्नमुञ्चन्मुखतोरुषा महिं निर्विरुद्धं कर्तुं संवर्तक इवात्यये भस्मसात् क्रियमाणाम् अस्तान् द्रुमान् वीक्ष्य पितामहः आगतः शमयामास पुत्रान् बर्हिष्मतोनयैः तत्रावशिष्टो ये वृक्षा भीता दुहितरं तदा उज्जहृस्ते प्रचेतोभ्य उपदिष्टा स्वयंभुवा ते च ब्रह्मण आदेशान् मारीषामुपयोमिरे यस्या महदवज्ञानात् जन्यजनयो निजः चाक्षुषे त्वन्तरे प्राप्ते प्राक्सर्गे कालविद्रुते यः ससर्ज प्रजा इष्टा स दक्षो दैवचोदितः यो जायमानः सर्वेषां तेजस्तेजस्विनां रुचां स्वयोपादत्तदाक्ष्याच्च कर्मणां दक्षमब्रुवन् तं प्रजासर्गरक्षायाम् अनादिरभिषिच्य च युयोजयुजैन्यांश स वै सर्वप्रजापतिन् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां चतुर्थस्कन्धे 30ोऽध्यायः। श्रीहरये नमः। श्रीहरये नमः। श्रीहरये नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द। सद्गुरुनाथ महाराज की जय।